पशुभ्यश्च मह्यमावजीवनं जनिषोदशा मानो हि पुंसीर्जातवेदो गावस्त्वं पुरुषं जगत् अभिप्रदग्न आगहि श्रियाम परिपातया सम्राजं च विराजं चाभिश्रीर्व्याजनभृहे लक्ष्मीराष्ट्रस्य या मुखेदया मासगुं सृजामहे श्रीरस्तु समस्तसन्मङ्गलानि सन्तु नित्यश्रीरस्तु नित्यसन्मङ्गलानि भवन्तु गोविन्द श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाय श्रीनिवासाय मङ्गलम् लक्ष्मी सविभ्रमालोकशुभ्रो विभ्रमचक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् श्रीवेङ्कटाद्रिशृङ्गाग्रमङ्गलाभगनाङ्गये संपदे सर्वचेतसा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम् नित्याय निर्वध्याय सत्यानन्दचिदात्मने श्रीमद्वेङ्कटेशाय मङ्गलम् स्वतः सर्वविदे सर्वशक्तये सर्वशेषिणे वेङ्कटेशाय मङ्गलम् परस्मै ब्रह्मणे पूर्णकामाय परमात्मने परत्वाय वेङ्कटेशाय मङ्गलम् आकारतत्त्वमश्रान्तमात्मनामनुपश्यतारूपाय वेङ्कटेशाय मङ्गलम् प्रायस्वचरणौ पुंसां शरण्यत्वेन पाणिना श्रीमद्वेङ्कटेशाय मङ्गलम् तरङ्गैरतिशीतलैर्सिद्धरे विष्णुं वेङ्कटेशाय मङ्गलम् सद्भूषाम्बरहेलीनां सुषमावहमूर्तयेऽर्तिसमनायास्तु वेङ्कटेशाय मङ्गलम् श्रीवैकुण्ठविरक्ताय स्वामी पुष्करिणीपदे रममानाय वेङ्कटेशाय मङ्गलम् श्रीमत्सुन्दरजामातृमुनिमानसवासिने लोकनिवासाय वेङ्कटेशाय मङ्गलम् नमः श्रीवेङ्कटेशाय शुद्धज्ञानस्वरूपिणे वासुदेवाय शान्ताय श्रीनिवासाय मङ्गलम् नीराजनं गृहाणत्वं त्रैलोक्यं मङ्गलं कुरु सर्वैस्तपूर्वैराचार्यैः सत्विदायास्तु मङ्गलं वेदात्मकप्रमाणेन तात्विकैश्च प्रमातृभिः प्रमेयेन सह श्रीमान् वर्धतां यतिशेखरः అందరూ కూడా రెండు చేతులు పైకెత్తి గట్టిగా గోవిందా